ऊर्जत्वो जत्वोरस्तरायत्वो यहैव स्रोतोपापादाता तद्बोधिताते उत्तरोक्त्यामापेतरौ पत्येन उपत्ति राजपापूर्णवेत्ति तदातः शरीराजनेन्द्रागच्छति उपोपेन्नमाकरमनोजयन्नस्य प्रजाये मातातेति निहानं निहानां ते निहानं निहानां पितरो जीवं प्रातः कुर्वाणितमेव वन्दानाभिताक्षे देवाः युजं यद्देवानां प्रयायुधं तन्मे अस्मत्प्रयायुधं तेनाधाता सहस्रेन्द्रसदायुधेवापतो तेना देवपादब्रह्माणादीपाता वेदीपाताय दीर्घायुत्वाय बलाय मध्यामे सुप्रभात्वाय दाताभो जीवशरदस्वक्रस्य कलीनाकादचक्षुर्गादचक्षुर्मेदेः चक्रेण लक्ष्मीः प्रयुजे अग्निर्ब्रह्माग्निर्यज्ञो वनस्पतिर्व्यक्त्याः।